श्रीसीतारामचन्द्रो देवता अनुष्ठुप्छन्दः सीताशक्तिः श्रीमद् हनुमानकीलकम् श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेदा धृत शर धनुषम् बद्ध पद्मासनस्थम् पीतम् वासो वसानम् नव कमल दल स्पर्धि नेत्रम् प्रसन्नम् वामाङ्कारूढ सीता मुख कमल मिलल् लोचनम् नानालङ्कार दीप्तम् ददत मुरुजटा मण्डलम् रामचन्द्रम् स्तोत्रम् चरितं रघुनाथस्य शत कोटि प्रविस्तरम् एकैकमक्षरम् पुंसम् महापातक ध्यात्वा नीलोत्पल श्यामम् रामम् राजीव लोचनम् जानकील लक्ष्मणोपेतम् जटा मुकुट मण्डितम् सासि तूर्णधनुर्बाणम् पाणिम् स्वलीलया जगत्रातुम् आविर्भूतमजम् विभुम् राम रक्षाम् पठेत् प्राज्ञ पापग्नीम् सर्वकामदाम् शिरो मे राघव पातु भालम् दशरथात्मजः रथाभजः कौसल्येयो दृशो पातु विश्वामित्र प्रिय श्रुतिः घ्राणम् पातुम् मुखत्राता मुखम् सौमित्रिवत्सलः जिह्वाम् विद्यानिधि पातु कण्ठम् भरत वन्दितः स्कन्धौ दिव्या युधप्पातु भुजौ भग्नेशकर्मुकः करौ सीतापति पातु हृदयम् जामतज्ञजित् मध्यम् पातु खर ध्वंसि नाभिम् जाम्बवदाश्रयः सुग्री वेषक् कटिप्पातु सक्थिनी हनुमत् प्रभुः ऊरु रघुत्तमप्पातु रक्ष कुलविनाशकृताः जानुनीसेतु कृत्पातु जङ्घे दश मुखान्तकः पादौ विभीषणः श्रीधः पातु रामोऽखिलं वपुः एतां राम बलोपेतां रक्षान् सुकृति पठेत् सचिरायु सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमच्चारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितम् राम नामभिः रामे ति राम भद्रेति रामचन्द्रेति वा स्मरन् नरौ न लिप्यते पापैर्भुक्तिम् मुक्तिम् च विन्दति मन्त्रेण राम नाम्नाम् विरक्षितम् यः कण्ठे धारये करस्था सर्वसिद्धयः वज्र पञ्जर यो राम कवचम् स्मरेत् अव्याहताज्ञाः सर्वत्र लभते जय मङ्गलम् आतिष्ठवान् यथा स्वप्ने राम रक्षामि माम् हरः तथा लिखितवान् प्रातः प्रबुद्धो बुध कौशिकः आराम कल्प वृक्षाणाम् विराम सकलापदाम् अभिराम श्रीलोकानाम् राम, राम श्रीमानसन प्रभुः तरुणौ रूप सम्पन्नौ सुकुमारौ महाबलौ पुण्डरीक विशालाक्षौ चीर कृष्णाजीनाम् वरौ दान्तो तापसौ ब्रह्मचारिणौ पुत्रौ दश शरथस्यैतौ भ्रातरो राम लक्ष्मणौ शरण्यौ सर्व सत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्ष कुल निहन्तारौ त्राये तान्नो न गुत्तमौ आत्तसज्ज धनुषा विशु स्पृशावक्षयाशु घनिशङ्गिनौ रक्षणाय मम राम लक्ष्मणावकतः पथि सदैव गच्छताम् सन्नदः कवची खड्गी चाप बाणधरो युवा गच्छन् मनोरथोऽस्माकम् रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणानुचरो बली काकुत्स्थक्पुरुषपूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो वेद्यो यद्येष जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपे नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दुर्वाद लश्यामम् पद्माक्षम् पीतवाससम् स्तुवन्ती नामभिर्दिव्यैर्न ते संसारिणौ नरः रामम् लक्ष्मण पूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् काकुस्थम् करुणाणवम् गुणनिधिम् विप्रियम् धार्मिकम् राजेन्द्रम् सत्यसन्धम् दशरथ तनयम् मलम् शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुल राघवं राघवम् रावणारिम् रामाय राम भद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय नाथा सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रामरण कर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीराम चन्द्र चरणौ मनसा स्मरामि श्रीराम चन्द्र चरणौ वचसा गृणामि श्रीराम चन्द्र चरणौ शिरसा नमामि श्रीराम चन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता पिता रामचन्द्र स्वामी रामो मत्सखा सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालून्यानञ्जा नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजम् पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामम् रणरङ्गीरम् राजीव नेत्रम् रघुवंशनाथम् कारुण्य रूपम् करुणाकरम् तम् श्रीराम शरणम् प्रपद्ये मनोजवम् मारुत तुल्य वेगम् चितेन्द्रियम् बुद्धिमतां वरिष्ठम् वातात्मजम् वानर यूथ मुख्यम् श्रीराम दूतम् शरणम् प्रपद्ये पूजन्तम् राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविताशा शाखां वन्दे वाल्मीकि कोकिलम् आपदामपहर्तारम् दातारम् सर्व सम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहं भर्जनम् भव बीजानाम् अर्जनम् सुख सम्पदाम् तर्जनम् यम राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरच मू रामाय तस्मै नमः रामान्नास्ति नास्ति परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धराः श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनाम नाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम नाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम नाम तत्तुल्यम् राम नाम वरानने